अथ ध्यानम् अरुणकमलसंस्था तद्रजः पुञ्जवर्णा करकमलधृतेष्टा भीतियुग्माम्बुजाता मणिमुकुटविचित्रालङ्कृतिः पद्ममाला भवतु भुवन माता सन्ततं श्री नमः हरि ओं हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्ययिल्लक्ष्मीं जातवेदो माव तामावहजातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयङ्गामश्वं पुरुषानहम् अश्वपूर्वा रथ मध्या हस्तिनाद प्रबोधिनी श्रिय देवी मुपवे श्रीर्मा देवी जुषता कां सोस्मता हिण्य प्राकारा आर्द्राज्वलती तृप्तापयती चंद्रा प्रभासाँ यशसा ज्वल श्रृये देवुष्टा मुदारा तां पद्मिनीमीं शरणमहं प्रपद्ये अलक्ष्मीर्मे नशतां त्वां वृणे आदित्यवर्णे तमसोधिजातो वनस्पतिस्तव बिल्वा तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपयन्तु मान्देव सखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठामलक्ष्मीन्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वान् निर्णुदमे गृहान् गन्धद्वारान् दुराधर्शान्नित्यपुष्टाङ्करिषिणीं ईश्वरीं सर्वभूतानां तामिहोपौवये श्रियं मनसः काममाकृतिं वाचः सत्यमशीमहि पशूनां रूपमन्यस्य मयि श्रीश्रियतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपस स्निग्धा निचिक्ल तवस मे गृहे नीचदेवी मातर श्रिवासये कुे आर्द्रं पुष्कणी पुष्टि सुवर्ण हेम्मा सूर्या हिण्यमयील जातवेदो मवह आर्द्रय यी यीं पिंग पद्मलि चन्द्रां हिरण्मयिल्लक्ष्मीं जातवेदो मावह ताममावह जातवेदो लक्ष्मीमनपगामिनीं यस्या हिरण्यं प्रभूतं गावो दास्योश्वान् विन्देयं पुरुषानहम् यश्चि प्रयतो बूतवा जुहुया दा जमन वहम् सूक्तम् पाञ्चदशर्चांच श्री कमस पद्मानने पद्मिनी पद्मपत्रे पद्मप्रिये पद्मदलायताक्षी विश्वप्रिये विश्वमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्स्व अश्वदायी गोदायी धनदायी महाधने धनं मे जुषतां देवि सर्वकामांश्च देहि मे पुत्रपौत्रं धनं धान्यं हस्त्यश्वाश्वतरीरथं प्रजानां भवतु माता आयुष्मन्तं करोतु मे धनम् अग्निर्धनं वायुर्धनं सूर्यो धनं वसु धनम् इन्द्रो बृहस्पतिर्वरुणो धनमश्विना वैनतेयसोमं पिब सोमं पिबतु वृत्रः सोमं, सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः न क्रोधो न च मात्सर्य न लोभो न शुभामति भवन्ति कृतपुण्यानां वक्त्या श्री सुक्तजापिना सरसिज सरोजहस्ते दवलतरान शोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरीप्रसीद मे श्रीवर्चस्वमायुष्यमारोग्यमाविदाचोभमानं मय्यते धनं पशुं सुपुत्रलाभं शतसंवत्सरं दीर्घमायुः ॐ महालक्ष्म्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात्